खमेसरा उदयपुर राजस्थान से। आज हम सब मंथन खमेसरा के जन्मदिन को जैन संस्कार विधि से मनाने के लिए एकत्रित हुए हैं। जैन संस्कार विधि से मनाए जा रहे इस कार्यक्रम में किसी भी तरह की सचित वस्तु का उपयोग नहीं किया जाता है और अपने मूल मंत्रों का उपयोग करते हुए मंगल भावना प्रेषित की जाती है। आओ मिलकर हम जैन संस्कार विधि से इस कार्यक्रम को आगे बढ़ाते हैं। सर्वप्रथम मंथन खमेसरा से निवेदन, अपना स्थान ग्रहण करें। अब हमने यहाँ पर एक लाल कपड़ा बिछाकर बाजोट पर मोली से बांधा है। उसके बाद चावल से स्वस्तिक का अंकन किया है। उसके बीच में ज्ञान, दर्शन, चारित्र और तप के अंकन किया है। मंगल भावना यंत्र, जल कलश, पक्का पानी, उसके ऊपर मोली से बंधा हुआ गोला। आओ नमस्कार मंत्र का उच्चारण करते हैं। सभी ध्यान केंद्र पर अपना हाथ रखकर दोनों हाथ जोड़ें और आंखों को कोमलता से बंद करते हुए अपने आप में मंगल महसूस करें और नमस्कार मंत्र का गुणगान करें। ओम ह्रीं नमो अरहंताणं, ओम ह्रीं नमो सिद्धाणं, ओम ह्रीं नमो आयर्याणं, ओम ह्रीं नमो वज्रायाणं, ओम ह्रीं नमो लोए सव्वसाहुणं, एषो पंचणमुक्कारो सव्वपावपनासनो, मंगलाणं च सव्वेसिं परमं हवै मंगलम, परमं हवै मंगलम। अब इसके बाद हम थाली में अरहम का अंकन करेंगे। एक स्वस्तिक का अंकन करेंगे। इसी के साथ हम आदिनाथ स्तुति करते हैं। तुभ्यं नमस्त्रिभुवनार्थिहराय नाथं, तुभ्यं नमः क्षितितलामूलभूषणाय, तुभ्यं नमस्त्रिजगतः परमेश्वराय, तुभ्यं नमो जिनबौद्धधिशोषणाय। सर्वमंगलमांगल्यं सर्वकल्याणकारणं प्रधानां सर्वधर्माणां जैनं जयति शासनं, जैनं जयतु शासनं। मंगलं भगवान वीरो, मंगलं गौतमो गणी, मंगलं स्थूलिभद्रद्या, जैन धर्मोस्तु मंगलम, जैन धर्मोस्तु मंगलम। अब हम मंथन को तिलक और हाथ में मौलिक बांधने में हाथ उठाओ। ओम ह्रीं श्रीं अर्हं अर्हद्भ्यो नमो नमः। ओम ह्रीं श्रीं अर्हं सिद्धेभ्यो नमो नमः। ओम ह्रीं श्रीं अर्हं आचार्येभ्यो नमो नमः। ओम ह्रीं श्रीं अर्हं उपाध्यायेभ्यो नमो नमः। ओम ह्रीं श्रीं अर्हं गौतम स्वामी प्रमुख सर्व साधुभ्यो नमो नमः। धम्मो मंगलमुखिटं अहिंसा संयमोतवो देवावितं नमं सन्ति जस्स धम्मे सयामणो, जस्स धम्मे सयामणो। इसी के साथ हमने यहाँ पर एक अरहम का अंकन किया है और स्वस्तिक का अंकन किया है। धर्मस्य शरणं ग्राह्यं सर्वदा सुखदं वरं, धर्मस्तात् पिता माता भ्राता समृद्धिदायक, भ्राता समृद्धिदायक। अब हम एक कागज से दीवार पर जन्म दिवस मंगलमय हो लिखेंगे। जन्म दिवस, सभी बोलेंगे, जन्म दिवस, जन्म दिवस मंगलमय हो, मंगलमय हो। मैं निवेदन करूंगा मंथन से सभी बड़ों के चरण स्पर्श करें और आशीर्वाद प्राप्त करें और सभी को जय जिनेंद्र बोले। जय महापुरुष। जय जिनेंद्र। अब ये मंगल भावना यंत्र आपके हाथ से यहाँ पर स्थापित करेंगे। एक बार खड़े हो जाए और हाथ लगा दें और साथ ही बोले, आप बैठे नीचे और आप बोले, श्री संपन्नो हम श्याम, श्रीं संपन्नो हम श्याम, दी संपन्नो हम श्याम, धृति संपन्नो हम श्याम, शक्ति संपन्नो हम श्याम, शांति संपन्नो हम श्याम, नंदी संपन्नो हम श्याम, तेज संपन्नो हम श्याम, शुक्ल संपन्नो हम श्याम। इसके साथ मैं आपको बताना चाहता हूँ, जैसे हमने मंगल भावना की स्थापना की है, इसके बीच में अरहम है। अरहम का मतलब है हम अपने तीर्थंकरों को याद करते हैं, तीर्थंकर को नमस्कार करते हैं और उनसे यह मंगल कामना करते हैं कि मैं लक्ष्मी संपन्न बनूं, मैं आभा संपन्न बनूं, मैं बुद्धि संपन्न बनूं, मैं धैर्य संपन्न बनूं, मैं शक्ति संपन्न बनूं, मैं शांति संपन्न बनूं, मैं आनंद संपन्न बनूं, मैं आलोक संपन्न बनूं और मैं पवित्रता संपन्न बनूं। इन्हीं के साथ अपन परमेष्टि वंदना करते हैं। पंच परमेष्टि को वंदना कर उनसे मंगल कामना लेते हैं। मंत्रों के द्वारा हम सभी मिलकर मंगल कामना करेंगे। बोलेंगे, अरहंतो भगवंत इंद्र महिता सिद्धाश्च सिद्धि स्थिता, आचार्यो जिन शासनोन्नतिकरा, पूज्या उपाध्यायका, श्री सिद्धांत सुपाठका मुनिवरा, रत्नत्रयाराधिका, पंचेते परमेष्टिन प्रतिदिनं कुर्वन्तु नो मंगलम, कुर्वन्तु नो मंगलम। अब इस स्वस्तिक मंत्र का उच्चारण करेंगे हम। नाणिनम दंसनेनम च चरितेन तहेवय कंतीय मुत्तीय वड्डमाणो भवाह्य, वड्डमाणो भवाह्य। नमी उण असुर सुर गरुल भव्यु भुयंग परिवेंदिये गय किले से अरिहे सिद्धाइरिये उज्जाए सब साहुयम, सब साहुयम। आपकी मंगल कामना के लिए नौ रोगा मंत्र का उच्चारण करेंगे। नौ रोगा नेव शोका न कल कलना नारी मारी प्रचारा नैव नेवार्धिना समाधिर्न च दूरधरिते दुष्ट दारिद्रतरनु नो शोकिन्याग्रहानो न हरिकरिणे गणा व्याल वेताल जालाः जायन्ते पार्श्वचिन्तामणि नतिवशतः प्राणिनां भक्तिभाजां, प्राणिनां भक्तिभाजां। इसी के साथ मैं नमस्कार महामंत्र की यह जो हमने प्रतिष्ठित किया है मंगल भावना, इसके साथ हम आगे बढ़ेंगे और इसी क्रम को आगे बढ़ाते हुए लोगस पाठ का उच्चारण करेंगे। जिनको भी लोगस पाठ शुद्ध आता है वह साथ में जुड़े। लोगस्स उज्जोय गरे धम्म तित्थय रे जिणे अरहंते कित्तैसं चौवीसंपि केवली उसभमजियं च वंदे संभवं विदंदनं च सुमयं च पौमपहं सुपासं जिणचन्दपहं वंदे सुईं च पुफ्फदन्तं सिंहलसिज्जं च वासुपूज्यं च विमलमनन्तं च जणं धम्मं सन्तिं च वन्दामि कुन्तुम् आरं च मल्लिं वंदे मुनिसुवयं नमिजिनं च वन्दामि रिठनेमिं पासं त वर्धमानं च। एवं मे अभित्वा विहुरमलापैरजर्मणा चौवीसंपि जिणवरा तित्यरा मे पश्यन्तु, तित्यरा मे पश्यन्तु। कित्तिय वन्दिय मये जय लोकसोत्तमा सिद्धा आरोग्य बोहि लाभं। समाहिवरमुत्तमं दिन्तु चन्देषु निम्मलयरा आयचेषु अयं पयासयरा सागर वर गंभीरा सिद्धा सिद्धि मम दिसन्तु सिद्धा सिद्धि मम दिसन्तु सिद्धा सिद्धि मम दिसन्तु। इसी के साथ हम लोगस पाठ के साथ ही आप सभी से निवेदन करेंगे कि एक बार मंथन के जन्म दिवस के लिए सभी एक साथ बोलेंगे 3 बार, जन्म दिवस मंगलमय हो। क्या बोलेंगे? जन्म दिवस मंगलमय हो, जन्म दिवस मंगलमय हो, जन्म दिवस मंगलमय हो। अब मैं मंथन का मुंह हम गुड़ रखा है, इससे मुंह मीठा कराएंगे और निवेदन करूंगा मंथन कुछ संकल्पों को स्वीकार करें। मैं जो बोलता हूं उसको पीछे पीछे वापस दोहराएंगे। हम अच्छे संस्कारों का जीवन जिएंगे। हम अच्छे संस्कारों का जीवन जिएंगे। देव गुरु और धर्म के प्रति, देव गुरु और धर्म के प्रति अपनी श्रद्धा पुष्ट रखेंगे। अपनी श्रद्धा पुष्ट रखेंगे। अंडा मांस मछली, अंडा मांस मछली व शराब का सेवन नहीं करेंगे। व शराब का सेवन नहीं करेंगे। विनम्रता व सहनशीलता, विनम्र और सहनशीलता के गुणों का विकास करेंगे। के गुणों का विकास करेंगे। प्रतिदिन नमस्कार महामंत्र का उच्चारण करेंगे। प्रतिदिन नमस्कार महामंत्र का उच्चारण करेंगे। हाँ, अब संस्कारक के नाते में आपसे जब ये कार्यक्रम संपन्न होने जा रहा है तो मैं आपसे किसी तरह की दक्षिणा की उम्मीद रखता हूं। तो आध्यात्मिक रूप से मैं आपसे और परिवार से एक दक्षिणा की उम्मीद रखता हूं कि आप रोज जब उठें तो उठते ही नमस्कार महामंत्र का ध्यान करके फिर आप बिस्तर छोड़ें। इस तरह का एक त्याग प्रत्याख्यान लें। आप बोलिए कि हाँ मैं लूंगा। हाँ मैं लूंगा। डेली उठते ही आपको जब उठे तो एक बार नमस्कार महामंत्र का उच्चारण करने के बाद आपको बिस्तर छोड़ना है। यह नित्य दिन का प्रयास होना चाहिए, ठीक है। उसके बाद में सभी की शुभकामना और मंगल कामनाएं आपके साथ है। इसी क्रम को हम आगे बढ़ाते हैं और मैं संस्कारकों की तरफ से जो हमारी तरफ से जो मंगल कामनाएं होती है, आशीर्वचन होते हैं, वो मैं आपको प्रेषित करूंगा। तुष्टिरस्तु वैसे तो गुरुदेव का और प्रभु का आशीर्वाद होता है, मगर जब संस्कारक के रूप में हम यहाँ हैं तो हम अपनी तरफ से जो आशीर्वाद होते हैं आशीर्वाद मंत्र के द्वारा आपको मंगल कामनाएं प्रेषित करूंगा। तुष्टिरस्तु, पुष्टिरस्तु, वृद्धिरस्तु, कल्याणमस्तु, अविघ्नमस्तु, आयुष्मस्तु, आरोग्यमस्तु, कर्म सिद्धिरस्तु, इष्ट संपत्तिरस्तु, पापानि साम्यन्तु, पुण्यवर्धताम, श्रीवर्धताम, कुल गोत्रे चाभिवर्धताम, स्वास्ति भद्रम चास्तु, स्वास्ति भद्रम चास्तु। इसका मतलब है आप सदैव स्वस्थ रहें, मंगलमय रहें, कल्याण आपका कल्याण हो, आपका स्वस्थ मंगलमय हो, आप के कुल का नाम चारों और चहु दिशाओं में वृद्धि करे। इसी के साथ आपके पूर्वजों का जो संस्कार है सभी आपको आदर्श रूप में मिले, इस तरह की मंगल कामना आपके प्रति करते हैं। और मैं आपको मंगल पाठ के द्वारा इस कार्यक्रम को समापन करते हैं। सब हाथ जोड़े। चत्तारि मंगलम, अरहंता मंगलम, सिद्धा मंगलम, साहू मंगलम, केवली पन्नतो धम्मो मंगलम, चत्तारि लोगुत्तमा, अरहंता लोगुत्तमा, सिद्धा लोगुत्तमा, साहू लोगुत्तमा, केवली पन्नतो धम्मो लोगुत्तमो, चत्तारि शरणं पवज्जामि, अरहन्ते शरणं पवज्जामि, सिद्धे शरणं पवज्जामि, साहू शरणं पवज्जामि, केवली पन्नतं धम्मं शरणं पवज्जामि। इसी के साथ आपको सदैव गुरु का आशीर्वाद प्राप्त हो, अरिहंतों का शरण प्राप्त हो। इसी के साथ मैं आपके प्रति खूब खूब मंगल कामना प्रेषित करता हूँ। और इस जैन संस्कार विधि में विविध मंत्रों के द्वारा जो हमने जैन संस्कार विधि को संपादित किया, इसमें किसी तरह की भूल रही हो तो मैं क्षमा याचना चाहता हूँ। 3 बार नमस्कार महामंत्र गिनेंगे। नमो अरहंताणम, नमो सिद्धाणम, नमो आर्याणम, नमो उज्जाणम, नमो लोये सव्वसाहुणम, नमो अरहंताणम, नमो सिद्धाणम, नमो आर्याणम, नमो उज्जाणम, नमो लोये सव्वसाहुणम, नमो अरहंताणम, नमो सिद्धाणम, नमो आर्याणम, नमो उज्जाणम, नमो लोये सव्वसाहुणम। एसो पंच नमस्कारो सव्व पावपणासनो मंगलानम च सव्वेसिंग परमं हवै मंगलम, परमं हवै मंगलम। आप इसको मंगल भावना यंत्र को अपने पूजा स्थान पर रख सकते हैं और इसी के साथ में आसपास में जो भी चारित्रात्मा है उनके दर्शन जरूर करें।